अङ्गङ्गरे पुलगभूषणमाश्रयन्ति गङ्गाङ्गनेव मुकुलाभरणं कमाला अङ्गीकृताखिलविभूतिरवाङ्कलीला माङ्गल्यदास्तु मम मङ्गलदेवराय मुक्तामुहूर्तिदधि वदने मुरारे प्रेमप्रभा प्रणिधानि कदा कदानि मालादृशोर्मधुकरीव महोद्भलेया श्यामे श्रियं दिशतु सागरसम्भवायाम् आमीलिदाक्षमधिकं यमुधा मुकुन्दम् आनन्दगन्धमणिमेक्षमनङ्गतन्त्रो आगेकरस्तिरिगरीगभस्मनेत्रं बुद्ध्यै भवेन्मम भुजङ्ग सायङ्घनायाम् वाग्वन्धरे मधुचितकृतकौस्तुभेय हारावलीव हरिनीलमयी विभाति कामप्रदा भगवदो अभिकटाक्षमालां कल्याणमावहतु मे कमलालयायाम् कालाम्बुधालिललिधोरसिकैढभारे दाराधरे स्फुरधिया दडिदङ्घने वे माधुः समस्तजगदां महनीयमूर्तिं पत्राणि मे दिशतु भार्गव नन्दनायाम् प्राप्तं पदं प्रथमदकलु यत्प्रभावत् माङ्गल्यभाजि मधुमादिनि मन्मथेन मय्यापदे तदिगमन्दिरमीक्षणार्थं मन्दालसं समधरालय कन्यकायाम् विश्वामरेन्द्रपदविप्रमदानदक्षम् आनन्दकेतुरधिकं मुरविद्विषोऽपि ईशन् निशीततु मयि क्षणमीक्षणाप्तम् इन्दीवरोदर सहोदर इन्दिरायाम् इष्टाविशिष्टमरयोऽभिययाधयात्र दृष्टा त्रिविष्टभवतं सुलभं लभन्ते दृष्टिप्रहृष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाम् तत्यार्थयानुभवनोऽत्र विनाम्बुधार मस्मिन्न किञ्चन विसङ्गति सौविषण्डे दुष्कर्म कर्म भवनीय शिराय दूरं नारायणप्रणयनीं नयनाम्बुवाहां कीर्तेवधेरि गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थिति प्रलयकेलिषु संस्थितायां तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रद्धै नमोऽस्तु शुभकर्मबलप्रसुद्ध्यै श्रद्धै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु चरवक्त्रनिधेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळीघनिभाननायै नमोऽस्तु दुःखोदधि जन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीडिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयाभरायै नमोऽस्तु सारङ्गायुधवल्लभायै नमोऽस्तु देव्ये भृगुनन्दनायै नमोऽस्तु विष्णोरुरसुस्थितायै नमोऽस्तु लक्ष्मे कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्ते कमलेक्षणायै नमोऽस्तु बुद्ध्यै भुवनप्रसूद्ध्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै संवत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी द्वद्बन्धनानि दुरितहरणोद्यतानि मामेव मादरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्दनोति वशनाङ्गमानसै वामुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवळदमां सुगन्धमाल्यशोभे
भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमज्ञो तिक्कस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वागिनी विमलजारुजलाप्लुताङ्गी प्रातर्नमामि जगदां जननीमशेष लोकादिनाथगृहिणीं ममृतात्रिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरभाङ्गै अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिरमी प्रयीन्वहं त्रयीमयं त्रिभुवनमादरं रमा गुणाधिका गुरुधरभाग्यभागिनः भवन्ति ते भुवि बुधभाविदासया।